नमः। जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्ते सुहृषिकेश महापुरुषपूर्वज। चितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावन नमस्ते सुहृषिकेश महापुरुषपूर्वज। देवानां दानवानां च सामान्यमधिदैवतं सर्वदा चरणद्वन्द्वं व्रजामि शरणं तव। एकस्त्वमसि लोकस्य स्रष्टा संहारकस्तथा अध्यक्षश्चानुमन्ता च गुणमाया समावृतः। संसारसागरं गुहुरम् अनन्तक्लेशभाजनं त्वामेव शरणं प्राप्य निस्तरन्ति मनीषिणः। न ते रूपं न चाकारो नायुधानि न चास्पदं तथापि पुरुषाकारो भक्तानां त्वं प्रकाशसे। नैव किञ्चित् परोक्षन्ते प्रत्यक्षोऽसि न कस्यचित् नैव किञ्चित् सिद्धन्ते न च सिद्धोऽसि कस्यचित्। कार्याणां कारणं पूर्वं वचसां वाच्यमुत्तमं योगानां परमां सिद्धिं परमं ते पदं विदुः। अहं भीतोऽस्मि देवेश संसारेऽस्मिन् भयावहे पाहि मां पुण्डरीकाक्ष न जाने शरणं परं। कालेष्वपि च सर्वेषु दिक्षु सर्वासु चाच्युत शरीरे च गतौ चापि वर्तते मे महद्भयम्। त्वत्पादकमलादन्यत् न मे जन्मान्तरेष्वपि निमित्तं कुशलस्यास्ति येन गच्छामि सद्गतिं। विज्ञानं यदिदं प्राप्तं यदिदं स्थानमार्जितं जन्मान्तरेऽपि मे देव मा भूत् तस्य परिक्षयः। दुर्गतावपि जातायां त्वद्गतो मे मनोरथः यदि नाशं न विन्देत तावतास्मि कृती सदा। न कलुषं चित्तं मम ते पादयोः स्थितं कामये वैष्णवत्वंसु सर्वजन्मसु केवलम्। इत्येवमनया स्तुत्या स्तुत्वा देवं दिने दिने किङ्करोऽस्मीति चात्मानं देवाय एवं निवेदयेत्। सर्वेषु देशकालेषु सर्वावस्थासु चाच्युत किङ्करोऽस्मि हृषीकेश भूयो भूयोऽस्मि किङ्करः। यच्चापराधं कृतवान् अज्ञानात् पुरुषोत्तम मद्भक्त इति देवेश तत्सर्वं क्षन्तुमर्हसि। अहङ्कारार्थकामेषु प्रीतिरद्यैव नश्यतु त्वां प्रपन्नस्य मे देव वर्धतां श्रीमति त्वयि। क्वाहम् अत्यन्तदुर्बुद्धिः क्व चात्महितवीक्षणं यद्धितं मम देवेश तद् आज्ञापय माधव। सोऽहं ते देवदेवेश नार्चनादौ स्तुतौ न च सामर्थ्यवान् कृपामात्र मनोवृत्तिप्रसीद मे। उपचारापदेशेन कृतान् हर मया अपचारान् मान् सर्वान् क्षमस्व पुरुषोत्तम। उपचारापदेशेन कृतान् हर मया अपचारान् मान् सर्वान् क्षमस्व पुरुषोत्तम।